मम प्रियाः देशवासिनः, प्रायशः मन की बात इत्यस्मिन् भवतां नैके प्रश्नाः भवन्ति। अस्मिन् पर्याये अहं चिन्तितवान् यत् किमपि पृथक् करणीयम्। अहं भवतः प्रश्नान् कुर्याम्। मम प्रश्नान् ध्यानेन शृण्वन्तु। ओलिम्पिक् इत्यत्र वैयक्तिकस्वर्णपदकविजेता प्रथमः भारतीयः कः आसीत्? ओलिम्पिक् इत्यत्र कस्यां क्रीडायां भारतम् एतावता सर्वाधिकानि पदकानि प्राप्नोत्? ओलिम्पिक् क्रीडासु कः क्रीडकः सर्वाधिकानि पदकानि विजितवान्? भवन्तः मह्यम् उत्तराणि प्रेषयेयुः उत न, परन्तु माइगोव इत्यस्मिन् ओलिम्पिक् सम्बद्धा या प्रश्नोत्तरी विद्यते तत्र यदि प्रश्नानाम् उत्तराणि प्रदास्यन्ति तर्हि नैकान् पुरस्कारान् प्राप्स्यन्ति। एतादृशाः सर्वे प्रश्नाः माइगोव इत्यत्र रोड टू टोक्यो क्विज इत्यत्र वर्तन्ते। भवन्तः रोड टू टोक्यो क्विज इत्यत्र भागं वहन्तु। भारतेन पूर्वं कीदृशं प्रदर्शनं कृतं वर्तते? अस्माकं टोकियो ओलिम्पिक्स् इत्यस्मै साम्प्रतं कीदृशी सज्जा वर्तते इत्येतत् सर्वं स्वयं जानन्तु, अन्यान् अपि सूचयन्तु। अहं भवतः सर्वान् साग्रहं वक्तुमिच्छामि यत् भवन्तः एतस्यां प्रश्नोत्तरीस्पर्धायाम् अवश्यं भागं वहन्तु। सखायः, यदा टोकियो ओलिम्पिक्स् इत्यस्मिन् सन्दर्भे वार्ता जायमाना वर्तते तदा मिल्खा सिंह सदृशं सुप्रसिद्धं क्रीडकं कथं विस्मर्तुं शक्नुमः? कतिपयदिनेभ्यः पूर्वं कोरोना रोगः तम् अस्मत् अपाहरत्। यदा सः चिकित्सालये आसीत् तदा तेन सह वार्तालापाय मह्यं सदवसरः सम्प्राप्तः आसीत्। वार्तालापसन्दर्भे अहं तं साग्रहम् उक्तवान् यत् भवता 64,900तमे वर्षे टोकियो ओलिम्पिक्स् इत्यत्र भारतस्य प्रातिनिध्यं कृतमासीत्। अतः पर्यायेऽस्मिन् यदा अस्माकं क्रीडकाः ओलिम्पिक्स् निमित्तं टोकियो नगरं प्रति गच्छन्तः सन्ति, अवसरेऽस्मिन् भवता अस्माकं क्रीडकानां मनोबलं वर्धनीयं वर्तते। ते स्वीयसन्देशेन प्रेरणीयाः सन्ति। सः क्रीडाविषयम् अवलम्ब्य एतादृशः समर्पितः आसीत् यत् सः रुग्णावस्थायाम् अपि शीघ्रमेव एतदर्थम् अङ्गीकृतवान्। परन्तु दौर्भाग्येन विधात्रे अन्यद् एव इष्टम् आसीत्। मम अद्यापि स्मरणं वर्तते यत् 14,200तमे वर्षे सः सूरतं प्रति आगतः आसीत्। वयं नाइट मैराथन इति रात्रिसुदीर्घधावनस्य उद्घाटनं कृतवन्तः आस्म। तस्मिन् समये तेन सह क्रीडाविषयकः यः वार्तालापः सञ्जातः तेन मह्यमपि महती प्रेरणा लब्धा। वयं सर्वे जानीमः यत् मिल्खा सिंह महोदयस्य समग्रः परिवारः क्रीडायै समर्पितः अवर्तत। अयं हि भारताय गौरववर्धकः वर्तते। सखायः, यदा प्रतिभा, समर्पणं, दृढसङ्कल्पः, क्रीडकीयभावना चेत्येतानि एकत्र मिलन्ति तदा कश्चन विजेता जायते। अस्मद्देशे तु क्रीडकाः आधिक्येन लघुभ्यः नगरेभ्यः निर्गच्छन्ति। टोकियो नगरं प्रति गच्छति ओलिम्पिक् दले नैके एतादृशाः क्रीडकाः सन्ति येषां जीवनं बहु प्रेरयति। अस्माकं प्रवीण जाधव महोदयस्य विषये भवन्तः श्रोष्यन्ति चेत् भवन्तः अपि अनुभविष्यन्ति यत् कियन्तं कठिनं सङ्घर्षं सम्मुखीकृत्य सः अत्र सम्प्राप्तः वर्तते। प्रवीण जाधव महोदयः महाराष्ट्रस्य सातारा जनपदस्य कस्यचित् ग्रामस्य वास्तव्यः वर्तते। आर्चरी इत्यस्याः क्रीडायाः उत्तमः क्रीडकः। तस्य पितरौ कर्मकरवृत्तिना कुटुम्बं सञ्चालयतः। साम्प्रतं च तस्य पुत्रः स्वकीयायै प्रथमायै ओलिम्पिक् क्रीडायै टोकियो नगरं प्रति गच्छति। न केवलम् एतत् तस्य मातृपितृभ्यां गौरवविषयः, अपि तु अस्मभ्यं सर्वेभ्यः अयं गौरवाय वर्तते।
एवमेव इतोपि एका क्रीडिका वर्तते नेहा गोयल महोदया। नेहा टोकियो नगरं प्रति गच्छतः महिला हॉकी दलस्य सदस्या वर्तते। तस्याः माता भगिनी च द्विचक्रिकायाः यन्त्रागारे कार्यं कृत्वा परिवारस्य व्ययवहनं करोति। नेहायाः इव दीपिकायाः जीवनयात्राम् अपि बहु उच्चावचः वर्तते। दीपिकायाः पिता ऑटोरिक्शा चालकः अस्ति। तस्याः च माता अनुवैद्या वर्तते। अवधेयास्पदं यत् दीपिका साम्प्रतं टोकियो ओलिम्पिक्स् इत्यत्र भारतपरतया एकाकिनी महिला शरस्सञ्चालिका वर्तते। कदापि पूर्वं विश्वस्य प्राप्तप्रथमस्थानीयया शरस्सञ्चालिकया सह अस्मदीयाः नैकाः शुभकामनाः वर्तन्ते। सखायः, जीवने वयं यत्रापि प्राप्नुमः, यावन्तमपि उच्चत्वम् अधिगच्छामः, आधारेण सह संयोगः अस्मान् सदैव मूलाबद्धं करोति। संघर्षदिनानन्तरम् अधिगतसाफल्यस्य आनन्दः अतुलनीयः भवति। टोकियो गन्तृभिः अस्माकं क्रीडकैः बाल्ये साधनसंसाधनानां न्यूनत्वं सम्मुखीकृतं, परं ते सततं संलग्नाः अवर्तन्त, सन्नद्धाः अवर्तन्त। उत्तरप्रदेशे मुजफ्फरनगरस्य प्रियङ्का गोस्वामिनः जीवनमपि बहु शिक्षाप्रदं वर्तते। प्रियङ्कायाः पिता बसयानसंवाहकः अस्ति। बाल्ये प्रियङ्कायै तं स्यूतम् अतीव अरोचत यं पदकाधिगन्तारः अवाप्नुवन्ति। एतस्य एव आकर्षणेन एषा प्रथमवारं धावनस्पर्धायां भागं गृहीतवती। अद्यैषा एतत् क्रीडायाः अग्रगण्या वर्तते। भल्लप्रक्षेपकक्रीडायां स्पर्धी शिवपालसिंहः बनारसवास्तव्यः वर्तते। शिवपालमहोदयस्य तु परिवारः एव एतत् स्पर्धया सम्बद्धः वर्तते। अस्य पिता, पितृव्यः, भ्राता च सर्वे भल्लक्षेपणे निपुणाः सन्ति। परिवारस्य एषैव परम्परा तस्मै टोकियो ओलिम्पिक् क्रीडासु सहयोगिनी भविष्यति। टोकियो ओलिम्पिक् गन्तृषु चिराग शेट्टी, तस्य सहयोगिनः सात्विकसाईराजस्य च उत्साहः उत्प्रेरकः अस्ति। अचिरमेव चिरागस्य मातामहः कोरोनासङ्क्रमणेन निधनं यातः। सात्विकः स्वयमपि विगतवर्षे कोरोनापीडितः जातः, परं तथापि एतौ पुरुषाणां मेन्स् डबल् शटल् कॉम्पिटिशन् इति स्पर्धासु सर्वश्रेष्ठप्रदर्शनार्थं संलग्नौ स्तः। अन्येन एकेन क्रीडकेन अहं भवतः परिचयं विधास्यामि। एषः हरियाणायाः भिवानीतः मनीष कौशिकः अस्ति। मनीषः कृषकपरिवारेण सम्बद्धः। बाल्ये कृषिकर्म कुर्वन्नेव मनीषः मुष्टियुद्धं प्रति उत्सुकः अभवत्। अद्य सैव अभिरुचिः तं टोकियो स्पर्धासु नयति। एका अन्या क्रीडिका CA भवानी देवी अस्ति। नाम्ना भवानी एषा खड्गविद्या निपुणा वर्तते। चेन्नई वासिनी भवानी प्रथमा भारतीया फेन्सर् इति अस्ति, यया ओलिम्पिक् स्पर्धासु प्रवेशः अधिगतः। मया कुत्रचित् पठितं यत् भवान्याः प्रशिक्षणसातत्यं सुनिश्चेतुं तस्याः मात्रा स्वीयानि आभूषणान्यपि न्यासत्वेन स्थापितानि। सखायः, एतादृशानि असङ्ख्यानि नामानि सन्ति, परं मनोगते कतिपयानामेव चर्चां कर्तुं शक्तवान्। टोकियो गम्यमानस्य प्रत्येकं क्रीडकस्य विशिष्टसङ्घर्षः, वर्षाणां परिश्रमः च अवर्तत। ते केवलम् आत्मनः कृते नैव, अपि तु देशस्य कृते गच्छन्ति। एतैः क्रीडकैः भारतस्य गौरवः अभिवर्धनीयः, जनहृदयं चापि जेतव्यम् इति कृत्वा अहं देशवासिनः समाह्वयामि यत् बोधपूर्वकम् अबोधपूर्वकं वा एतेषु क्रीडकेषु अपेक्षाभारं नैव आरोपितव्यम्, अपि तु मुक्तहृदयेन एतेषां सर्वेषाम् उत्साहवर्धनं करणीयम्।
सामाजिकमाध्यमेषु भवन्तः चीयर फॉर इंडिया माध्यमेन क्रीडकेभ्यः शुभकामनाः व्याहर्तुं पारयन्ति। भवन्तः यदि किमपि नवाचारं कर्तुम् इच्छन्ति तर्हि अवश्यम् आचरन्तु। यदि भवन्तः किमपि अपूर्वं कल्पयन्ति यदस्माकं क्रीडकानां कृते देशेन सम्भूय आचरितव्यं तर्हि मह्यम् अपि अवश्यं प्रेषणीयम्। वयं सम्भूय टोकियो गन्तॄणां क्रीडकानां समर्थनम् आचरिष्यामः। चीयर फॉर इंडिया, चीयर फॉर इंडिया, चीयर फॉर इंडिया। मम प्रियाः देशवासिनः, कोरोना विरुद्धम् अस्माकं देशवासिनां युद्धं सततं प्रवर्तते। परम् अस्मिन् युद्धे वयं सर्वे मिलित्वा नैकानि असाधारणानि लक्ष्यानि प्राप्नुवन्तः स्मः। कतिपयदिनानि पूर्वमेव अस्माकं देशेन एकम् अभूतपूर्वं कार्यं कृतम्। जून मासस्य 21 दिने सूच्यौषधाभियानस्य अग्रिमं चरणम् आरब्धम्। अथ तस्मिन्नेव दिवसे देशस्य 86,00,000 जनेषु निःशुल्कं सूच्यौषधम् आरोप्य कीर्तिमानम् अपि स्थापितम्, तदपि एकस्मिन् एव दिवसे। एतावत्यां बृहत् संख्यायां भारतप्रशासनपक्षतः निःशुल्कं सूच्यौषधारोपणम् एकस्मिन् एव दिवसे अभवत्। स्वाभाविकरूपेण अस्य चर्चा महता प्रमाणेन अभवत्। सखायः एकवर्षपूर्वं सर्वेषां समक्षं प्रश्नः आसीत् यत् वैक्सीन् इति सूच्यौषधं कदा उपलप्स्यते। अद्य वयम् एकस्मिन् दिने लक्षशः जनेभ्यः भारतनिर्मितं सूच्यौषधं निःशुल्कं संयोजयन्तः स्मः। अथ एषा एव नवभारतस्य शक्तिः अस्ति। सहयोगिनः, सूच्यौषधीया सुरक्षा देशस्य प्रत्येकं नागरिकाय मिलेत् तदर्थम् अस्माभिः प्रयासरतैः भवितव्यम्। नैकेषु स्थानेषु सूच्यौषधसम्बद्धान् सन्देहान् समापयितुं नैकानि सङ्घटनानि, लोकसंस्थाश्च समक्षम् आगताः। वयं च मिलित्वा समीचीनं कार्यं कुर्वन्तः स्मः। चलामः वयमपि अद्य एकं ग्रामं प्रति, तैः सह सूच्यौषधविषये सम्भाषयामः। चलामस्तर्हि मध्यप्रदेशस्य बैतूलजनपदस्य डुलारिया ग्रामं प्रति। प्रधानमन्त्री: हरिः ओम्। राजेशः: नमस्कारः। प्रधानमन्त्री: नमस्ते भोः। राजेशः: मम नाम राजेशः हिरावे, ग्रामपञ्चायत् डुलारिया, भीमपुर ब्लॉक इति। प्रधानमन्त्री: राजेश महोदय, अहं ज्ञातुमिच्छामि यद् अधुना भवतः ग्रामे कोरोना स्थितिः कीदृशी अस्ति। राजेशः: महोदय, अत्र कोरोना संक्रमणस्थितिः तु नास्ति अधुना। प्रधानमन्त्री: किमिदानीं जनाः रुग्णाः न सन्ति? राजेशः: आम्। प्रधानमन्त्री: ग्रामस्य जनसंख्या कियती अस्ति? कति जनाः सन्ति ग्रामे? राजेशः: ग्रामे 62,400 पुरुषाः, 32,300 च महिलाः सन्ति महोदय। प्रधानमन्त्री: अस्तु। राजेश महोदय, भवता सूच्यौषधं स्वीकृतं वा? राजेशः: न महोदय, अधुना न स्वीकृतम्। प्रधानमन्त्री: अरे, किमर्थं न? राजेशः: महोदय, अत्र कैश्चित् जनैः व्हाट्सएप इत्यत्र एवं भ्रमः उत्पादितः येन जनाः भ्रमस्थितौ आपतिताः। प्रधानमन्त्री: तर्हि किं भवतां मनसि अपि भीतिः अस्ति? राजेशः: आम् महोदय, सम्पूर्णे ग्रामे एतादृशः भ्रमः प्रसारितः आसीत्। प्रधानमन्त्री: अरे रे रे, एतत् किमुक्तं भवता? अवलोकयतु राजेश महोदय। राजेशः: आम्। प्रधानमन्त्री: भवन्तं मम सर्वग्रामवासिनः भ्रातृभगिनीः एतदेव कथयामि, यदि भीतिः अस्ति तर्हि अपाकुर्वन्तु। राजेशः: आम्। प्रधानमन्त्री:
अस्माकं सम्पूर्णे देशे 31 कोटितोप्यधिकाः जनाः सूच्यौषधं सेवितवन्तः। राजेशः: आम्। प्रधानमन्त्री: भवान् जानाति किल, अहं सूच्यौषधस्य मात्राद्वयमपि स्वीकृतवान् अस्मि। राजेशः: आम् महोदय। प्रधानमन्त्री: अयि भोः, मम माता तु प्रायः 100 वर्षीया अस्ति। सा अपि सूच्यौषधस्य मात्राद्वयं स्वीकृतवती। अनेन कदापि कोऽपि ज्वरग्रस्तः तु भवति, परं तत्तु अत्यन्तं सामान्यम् एव। कतिपयेभ्यः होराभ्यः एव ज्वरः तिष्ठति, परं सूच्यौषधस्य अस्वीकरणं सङ्कटजन्यं भवितुम् अर्हति। राजेशः: आम्। प्रधानमन्त्री: अनेन भवन्तः आत्मानं तु सङ्कटे स्थापयन्ति, सहैव कुटुम्बं ग्रामं चापि सङ्कटयुतं कुर्वन्ति। राजेशः: आम्। प्रधानमन्त्री: अथ च राजेश महोदय, यावत् शीघ्रं सूच्यौषधं स्वीकरोतु। एवं च ग्रामवासिनः सर्वाः च सूचयतु यत् भारतप्रशासनं निःशुल्कं सूच्यौषधं वितरत् अस्ति। 18 वर्षदेशीयेभ्यः ततः अधिकेभ्यश्च जनेभ्यः एतत् निःशुल्कं सूच्यौषधम् अस्ति। राजेशः: आम् आम्। प्रधानमन्त्री: तर्हि भवान् अपि ग्रामे जनान् बोधयतु। अथ च ग्रामे तु भीतेः वातावरणस्य कारणमेव नास्ति। राजेशः: कारणम् एतदेव महोदय। केचन जनाः अनर्गलं मिथ्यासन्देशान् लिखितवन्तः, येन जनाः भीताः अभवन्। उदाहरणतः, अनेन सूच्यौषधेन ज्वरः भविष्यति। ज्वरस्यार्थः संक्रमणस्य इतोपि वर्धनम्, अर्थात् पीडितस्य मृत्युः इति। एवं प्रकारकाणि भ्रामकवचांसि प्रसार्यन्ते। प्रधानमन्त्री: ओहो, पश्यतु, अद्यत्वे तु एतावत्यः आकाशवाण्यः, एतावन्ति दूरदर्शनानि सन्ति, येन जनाः सरलतया अवगच्छन्ति। अन्यद् एकं भवते वदामि। भारतस्य नैके ग्रामाः एतादृशाः सन्ति यत्र सर्वे जनाः, अर्थात् 100% वासिनः सूच्यौषधस्य सेवनं कृतवन्तः। उदाहरणार्थं वदामि। राजेशः: आम् महोदय। प्रधानमन्त्री: काश्मीरे बान्दीपुरा जनपदः अस्ति। अस्मिन् जनपदे वियान् ग्रामस्य निवासिनः मिलित्वा 100% जनेभ्यः सूच्यौषधसेवनार्थं सङ्कल्पं स्वीकृतवन्तः, एतच्च पूर्णम् अपि कृतवन्तः। अद्यत्वे काश्मीरस्य अस्य ग्रामस्य 18 वर्षदेशीयाः ततः उपरि सर्वेपि सूच्यौषधं स्वीकृतवन्तः। नागालैण्ड् राज्यस्य अपि 3 ग्रामाणां विषये अहम् अजानं यत् तत्रापि सर्वैः 100% वासिभिः सूच्यौषधं स्वीकृतमस्ति। राजेशः: आम् आम्। प्रधानमन्त्री: राजेश महोदय, भवता अपि स्वग्रामे प्रतिवेशिग्रामेषु अयं विषयः प्रापणीयः। यथा च भवान् कथयति, अयं भ्रमः अस्ति। सत्यम्, अयं भ्रमः एव। राजेशः: आम् आम्। प्रधानमन्त्री: तर्हि भ्रमनिवारणं तु सूच्यौषधसेवनेन एव कर्तुं शक्ष्यति। अन्याञ्च तदा एव अवगामयिष्यति। करिष्यति किल? राजेशः: आम् महोदय। प्रधानमन्त्री: अवश्यं करिष्यति? राजेशः: आम् महोदय, अवश्यं। भवता सह सम्भाष्य एवम् अभासिषि यत् स्वयमपि टीकाकरणं कारयेयम्, अन्यांश्च विषयेऽस्मिन् बोधयेयम्। प्रधानमन्त्री: अस्तु, ग्रामे अन्यः कोऽपि अस्ति येन अहं वार्तां कर्तुं शक्नोमि? राजेशः: आम्, अस्ति महोदय। प्रधानमन्त्री: कः वार्तां करिष्यति? हरिः ओम् महोदय, नमस्कारः। प्रधानमन्त्री: नमस्ते महोदय, कः वदति? किशोरीलालः: श्रीमन्, मम नाम किशोरीलालः दूर्वे। प्रधानमन्त्री: तर्हि किशोरीलाल महोदय, अधुना राजेशवर्येण सह वार्ता प्रवृत्ता। किशोरीलालः: आम् श्रीमन्। प्रधानमन्त्री:
सः तु अत्यन्तं दुःखमनसा वदन्नासीत् यत् सूच्यौषधविषये जनाः विभिन्नाः वार्ताः कुर्वन्ति। किशोरीलालः: आम् प्रधानमन्त्री, भवता अपि एवं श्रुतं वा? किशोरीलालः: आम्, तादृशं श्रुतं तु अस्ति। प्रधानमन्त्री: किं श्रुतं? किशोरीलालः: यतो हि पार्श्वे महाराष्ट्रम् अस्ति, ततः केचन सम्बन्धिनः अथवा केचन जनाः मिथ्यासन्देशान् प्रसारयन्ति यत् सूच्यौषधसेवनेन सर्वे मृताः भवन्ति, कोऽपि अस्वस्थः भवति, एवं प्रकारेण जनाः भ्रमग्रस्ताः सन्ति, अतः औषधं न स्वीकुर्वन्तः सन्ति। प्रधानमन्त्री: नैव, किं कथयन्ति ते? अधुना कोरोना विषाणुः गतः एवं कथयन्ति वा? किशोरीलालः: आम् प्रधानमन्त्री, कोरोना संक्रमणेन न किमपि भवति इत्येवं कथयन्ति। किशोरीलालः: न महोदय, कोरोना गतः इति न वदन्ति। कोरोना अस्ति, परं ये सूच्यौषधं स्वीकुर्वन्ति ते सर्वे मृत्युं प्राप्नुवन्ति, एवं ते स्थितिं प्रतिपादयन्ति। प्रधानमन्त्री: अस्तु, एवं सूच्यौषधकारणेन मृत्युम् उपगच्छन्ति। किशोरीलालः: अस्माकं क्षेत्रम् आदिवासिक्षेत्रमस्ति श्रीमन्, एवम् अपि जनाः अत्र शीघ्रं भीताः भवन्ति। तत्रापि भ्रमोत्पादिकायाम् अवस्थायाम् अत्र जनाः सूच्यौषधं न स्वीकुर्वन्ति। प्रधानमन्त्री: पश्यतु किशोरीलाल महोदय। किशोरीलालः: आम् महोदय। प्रधानमन्त्री: मिथ्यावार्ताप्रसारकाः तु मिथ्याभाषणं कृत्वा वार्ताः सारयन्तः एव भविष्यन्ति। किशोरीलालः: आम्। प्रधानमन्त्री: अस्माभिः तु प्राणाः रक्षणीयाः, स्वदेशवासिनः रक्षणीयाः। अथ एवं यदि कोऽपि कथयति यत् कोरोना विषाणुः गतः, तर्हि भ्रमे नैव तिष्ठन्तु। किशोरीलालः: आम्। प्रधानमन्त्री: एषः रोगः बहुरूपधारी अस्ति। किशोरीलालः: आम् महोदय। प्रधानमन्त्री: असौ रूपं परिवर्तयति, नवरूपाणि आधृत्य उपस्थितः भवति। किशोरीलालः: आम्। प्रधानमन्त्री: अथ आत्मरक्षणाय मार्गद्वयम्। एकः तु कोरोनानिमित्तम् उद्घोषितानां नियमानां यथा मुखनासिकाच्छादकधारणं, फेनकेन वारं वारं हस्तप्रक्षालनं, परस्परं दौर्यं च स्थापनम्। द्वितीयः मार्गः अस्ति सूच्यौषधस्वीकरणं, तदपि एकम् उत्तमं सुरक्षाकवचम् अस्ति। तस्य अपि चिन्ता करणीया। किशोरीलालः: आम्। प्रधानमन्त्री: भवतु किशोरीलाल महोदय, एतद् वदतु। किशोरीलालः: आम् श्रीमन्। प्रधानमन्त्री: यदा जनाः भवता सह सम्भाषणं कुर्वन्ति, तर्हि भवान् जनान् कथम् अवगामयति? भवान् अवगामनं करोति उत स्वयमपि भ्रान्तः भवति? किशोरीलालः: किम् अवगामयामः महोदय? ते जनाः अधिकाः भवन्ति, तदा वयमपि भयग्रस्ताः भवामः किल? प्रधानमन्त्री: पश्यतु किशोरीलाल महोदय, मम वार्ता अद्य भवता सह जाता। भवान् मम सहयोगी अस्ति। किशोरीलालः: आम् महोदय। प्रधानमन्त्री: भवता न भेतव्यं, जनानाम् अपि भयं निष्कासनीयं। निष्कासयिष्यति किल? किशोरीलालः: आम् महोदय, निष्कासयामि श्रीमन्। जनानां भयम् अपि निष्कासयामि, स्वयमपि सूच्यौषधं स्वीकरिष्यामि। प्रधानमन्त्री: पश्यतु, मिथ्यायाम् अवधानं नैव करणीयम्। किशोरीलालः: आम्। प्रधानमन्त्री: भवान् जानाति किम्? अस्माकं वैज्ञानिकाः कियता परिश्रमेण सूच्यौषधं निर्मितवन्तः। किशोरीलालः: आम् महोदय। प्रधानमन्त्री: आवर्षम् अहर्निशम् अनुभविभिः वैज्ञानिकैः कार्यं कृतम्, अथ च अस्माभिः विज्ञाने वैज्ञानिकेषु च विश्वासः करणीयः।
मिथ्यावार्ताप्रसारकाः अपि वारं वारम् अवगमनीयाः यद् एवं न भवति। एतावन्तः जनाः सूच्यौषधं स्वीकृतवन्तः, तेभ्यः किमपि न जातम् इति। किशोरीलालः: आं महोदय, प्रधानमन्त्री, अथ मिथ्यावार्ताभिः आत्मानं रक्षणीयं, ग्रामः अपि रक्षणीयः। किशोरीलालः: आम् प्रधानमन्त्री, राजेशमहोदय, किशोरीलालमहोदयश्च भवादृशान् सहयोगिनः अहं कथयामि यत् भवन्तः स्वग्रामेषु एव न, अपि तु प्रतिवेशिग्रामेषु अपि मिथ्याप्रसरणम् अवरोधयन्तु, अथ च जनान् ज्ञापयन्तु यद् अस्मिन् विषये मया सह संवादः अभवत्। किशोरीलालः: आं महोदय, प्रधानमन्त्री, ज्ञापयतु, मम नाम ज्ञापयतु। किशोरीलालः: अवश्यं ज्ञापयामः, अथ च अन्यान् अवबोधयामः, स्वयमपि स्वीकरिष्यामः। प्रधानमन्त्री: भवतः सम्पूर्णग्रामाय मम शुभकामनाः प्रयच्छतु। किशोरीलालः: आं महोदय, प्रधानमन्त्री, अथ च सर्वान् कथयतु यदा क्रमः आगच्छेत्। किशोरीलालः: आं प्रधानमन्त्री, सूच्यौषधम् अवश्यं सेवनीयम्। किशोरीलालः: अस्तु श्रीमन् प्रधानमन्त्री, अहं वाञ्छामि यत् ग्रामस्य महिलाः, मातरः, भगिन्यः अस्मिन् कर्मणि अधिकाधिकं योजनीयाः, सक्रियरूपेण च ताः सहैव स्थापनीयाः इति। मातरः, भगिन्यः वा यदा कथयन्ति, कदाचित् तदा जनाः शीघ्रं मन्वते। भवतः ग्रामे यदा टीकाकरणं पूर्णं भविष्यति तदा मां सूचयिष्यति भवान्? किशोरीलालः: आं सूचयिष्यामि महोदय। प्रधानमन्त्री: अवश्यं सूचयिष्यन्ति किल? किशोरीलाल: आम्। प्रधानमन्त्री: अस्तु, अहं भवतां पत्रस्य प्रतीक्षां करिष्यामि। किशोरीलालः: आं महोदय। प्रधानमन्त्री: भवतु राजेशमहोदय, किशोरमहोदय, बहु धन्यवादः। भवता सह संवादार्थम् अवसरः लब्धः। किशोरीलालः: धन्यवादः महोदय, भवान् आवाभ्यां सह समभाषयत्, तदर्थं भवतेऽपि धन्यवादाः। सखायः: यदा कदापि वा एतत् विश्वस्मयी वस्तुस्थितेः अध्ययनस्य विषयः भविष्यति यत् भारतस्य ग्रामीणाः अस्मदीयाः वनवासी आदिवासी भ्रातृभगिन्यः कोरोनाकालेऽस्मिन् केन प्रकारेण स्वीयसामर्थ्यं बुद्धिमत्तां च परिचायितवन्तः। ग्रामीणाः सङ्गरोधनकेन्द्राणि निर्मितवन्तः। स्थानीयाम् आवश्यकतां परिलक्ष्य कोविड संरक्षणानि निर्मितवन्तः। ग्रामीणाः कस्मै अपि बुभुक्षितम् एव शयनाय अवसरं न कल्पितवन्तः। तैः कृषिकार्याणि अपि नैव स्थगितानि। समीपवर्तिनगराय दुग्धशाकादीनि प्रतिदिनं गच्छेयुः इत्यपि ग्रामीणाः निश्चितवन्तः। तात्पर्यम् इदं यत् स्वं रक्षितवन्तः, अन्यान् अपि रक्षितवन्तः। एतेन प्रकारेण एव अस्माभिः टीकाकरणाभियानेऽपि आचरणीयं वर्तते। अस्माभिः जागरूकैः भाव्यम्, अन्येऽपि जागरूकाः करणीयाः। ग्रामेषु प्रत्येकं जनाय टीका प्रदेया इति प्रत्येकं ग्रामस्य लक्ष्यं स्यात्। स्मर्तव्यम् इदं। किञ्च अहं भवतः सर्वान् विशेषतया वक्तुमिच्छामि। भवान् प्रश्नम् एकम् आत्मानं पृच्छतु। प्रत्येकं जनः सफलः भवितुम् इच्छति, परन्तु निर्णायकसफलतायाः मन्त्रः कः? निर्णायकसफलतायाः मन्त्रः अस्ति नैरन्तर्यम्। अतः अस्माभिः शिथिलैः नैव भाव्यम्, कस्मिन्नपि भ्रमे नैव भवितव्यम्। अस्माभिः सततं प्रयतनीयम्। कोरोना इत्यस्मिन् च जयः प्राप्तव्यः। मम प्रियाः देशवासिनः, अस्माकं देशे साम्प्रतं प्रावृट्कालः समागतः। मेघाः यदा वर्षन्ति तदा केवलम् अस्माकं कृते एव न वर्षन्ति, अपि तु अनागतवंशानाम् अपि कृते वर्षन्ति।
वर्षाजलं भूमौ एकत्रितं भवति, भूजलस्तरं चापि उन्नयति। अनेनैव कारणेन अहं जलसंरक्षणं देशसेवायाः एव अन्यरूपं मन्ये। भवद्भिरपि दृष्टं स्यात् यदस्मासु नैकजनाः एतत् पुण्यं स्वीयदायित्वम् इव स्वीकृत्य संलग्नाः सन्ति। एतादृशः एकः जनः उत्तराखण्डे पौढीगढ़वालस्य सच्चिदानन्दभारती अस्ति। भारतीवर्यः एकः शिक्षकः अस्ति। तेन च स्वीयैः कार्यैः अपि जनाः सुशिक्षिताः। तस्य परिश्रमेणैव अद्य पौढीगढ़वालस्य उफरैंखालक्षेत्रे जलसङ्कटम् अवसितमस्ति। जनाः यत्र जलाय अभिलषन्ति स्म तत्र अधुना आवर्षं जलापूर्तिः प्रवर्तमाना वर्तते। सखायः पर्वतेषु जलसंरक्षणस्य पारम्परिकोपायः अवर्तत, यद्धि चालखाल अर्थात् जलसञ्चयनाय खातनिर्माणम् इति नाम्ना ज्ञायते। अस्यां परम्परायां भारतीमहोदयेन कतिपयाः नूतनविधयः अपि संयोजिताः। असौ सततं दीर्घलघ्वाः तडागाः अकारयत्। एतेन न केवलम् उफरैंखालक्षेत्रस्य पर्वताः हरितभरिताः जाताः, अपि तु पेयजलसङ्कटमपि अवसितम् अभवत्। एतद् ज्ञात्वा भवन्तः आश्चर्यान्विताः भविष्यन्ति यत् भारतीमहोदयेन आसाम्प्रतं 30,000 तडागाः कारिताः सन्ति। एषः महानुभावः भगीरथकार्यम् आसाम्प्रतं सञ्चालयति, जनांश्च प्रेरयति। सखायः उत्तरप्रदेशस्य बांदाजनपदे अन्धावग्रामजनैः एतादृशः एव अपूर्वप्रयासः आचरितः। तैः स्वीयाभियानम् अतिरुचिरनाम्ना अभिधीयते। यद्धि अस्ति क्षेत्रस्य जलं क्षेत्रे, ग्रामस्य जलं ग्रामे इति। एतदभियानान्तर्गतं ग्रामस्य नैकानि शतयोजनक्षेत्राणि परितः उच्चबन्धाः निर्मिताः, येन वर्षाजलम् एकत्रीभवति, भूम्यन्तर्गतञ्च समाहितं जायते। साम्प्रतम् एते जनाः क्षेत्रपरिधौ वृक्षरोपणस्य योजनामपि कुर्वन्ति। अर्थात् अधुना कृषकाः जलं, वृक्षं, धनञ्च त्रयमपि अधिगमिष्यन्ति। स्वीयोत्कृष्टकार्यैः तेषाम् अभिज्ञानं चतुर्दिक् प्रसरति। सखायः एतैः उत्प्रेरणामादाय अस्माभिरपि स्वीयपरिवेशे यथापि जलसंरक्षणं सम्भवं स्यात् तथा आचरितव्यम्। प्रावृडः एषः महत्त्वपूर्णावसरः अस्माभिः नैव स्खलितव्यः। मम प्रियाः देशवासिनः, अस्माकं शास्त्रेषु कथितमस्ति, नास्ति मूलमनौषधम्, अर्थात् पृथिव्यां कापि वनस्पतिः नास्ति यस्याः कश्चित् औषधीयगुणः न स्यात्। अस्माकं परितः बहुसङ्ख्याः वृक्षपादपाः सन्ति येषु अद्भुतगुणाः भवन्ति, परमनेकवारं वयं तान् विषये न जानीमः। मह्यं नैनीतालस्य एकेन मित्रेण परितोषेण अस्मिन् विषये पत्रम् अपि प्रेषितमस्ति। तेन लिखितं यदसौ अमृता अन्यासाञ्च वनस्पतीनां चमत्कारयुतानाम् औषधीयगुणानां विषये कोरोना प्रकोपानन्तरं ज्ञातवान्। परितोषेण अहम् अध्यर्थिता अस्मि यत् मन की बात माध्यमेन स्वीयप्रातिवेशिकवनस्पतीनां ज्ञानावाप्तुम् अन्येभ्यश्च संसूचनार्थं श्रोतारः निवेदितव्याः। वस्तुतः एषा अस्माकं शताब्दानां परम्परा अस्ति, या अस्माभिरेव संयोजनीया अस्ति। अस्यामेव दिशायां मध्यप्रदेशे सतनायाः मित्रं श्रीमान् रामलोटन कुशवाहा महोदयः अस्ति, येन अतिसराहनीयकार्यं कृतमस्ति। रामलोटन महोदयेन स्वीयक्षेत्रेषु स्वदेशीयः सङ्ग्रहालयः निर्मितः। अस्मिन् सङ्ग्रहालये तेन शताधिकाः औषधीयपादपाः, बीजाश्च सङ्गृहीताः। एते सुदूरक्षेत्रेभ्यः एकत्रिताः सन्ति। एतेन सहैव असौ प्रतिवर्षम् अनेकविधभारतीयशाकान् अपि उत्पादयति।
रामलोटनमहोदयस्य उद्यानं स्वदेशीसङ्ग्रहालयं च द्रष्टुं जनाः आगच्छन्ति। तेन च बहुविधज्ञानं चापि अधिगच्छन्ति। वस्तुतः एषः अत्युत्कृष्टः प्रयोगः अस्ति यत् देशस्य विविधक्षेत्रेषु कर्तुं शक्यते। अहमपि इच्छामि यत् भवत्सु ये जनाः एतावत् प्रयासं कर्तुं पारयन्ति ते अवश्यमेव कुर्वन्तु। एतेन भवन्तः आयस्य नूतनसाधनानि अपि उद्घाटयिष्यन्ति। अन्यलाभत्वेन स्थानीयवनस्पतीनां माध्यमेन भवन्तः क्षेत्रस्य अभिज्ञानमपि अभिवर्धयिष्यन्ति। मम प्रियाः देशवासिनः, कतिपयदिनानन्तरं जुलै मासस्य प्रथमदिवसे वयं राष्ट्रियचिकित्सकदिवसं मानयिष्यामः। एषः दिवसः देशस्य महतः चिकित्सकस्य राजनीतिज्ञस्य च डॉक्टर BC रायस्य जन्मदिवससमर्पितमस्ति। कोरोनाकाले चिकित्सकानां योगदानं प्रति वयं सर्वे आभारिणः स्मः। अस्माकं चिकित्सकैः स्वीयप्राणचिन्तां विहाय अस्मभ्यं सेवा प्रदत्ता अस्ति इति कृत्वा साम्प्रतिकः राष्ट्रियचिकित्सकदिवसः विशेषतरः सञ्जातः वर्तते। सखायः, चिकित्साजगतः सर्वाधिकसम्मानितेषु हिपोक्रेट्स् महोदयेन कथितमासीत्, Wherever the art of medicine is loved, there is also a love of humanity. यत्रापि चिकित्साकलायाः कृते स्नेहः भवति तत्र मानवतायाश्चापि कृते प्रेमभावः भवति। चिकित्सकाः अनया एव प्रेमशक्त्या अस्माकं सेवां कर्तुं प्रभवन्ति। अत एव अस्माकं दायित्वमस्ति यद्वयं तादृशेनैव स्नेहेन तेषां धन्यवादं व्याहराम, उत्साहमपि वर्धयाम। अस्माकं देशे अनेके जनाः सन्ति ये चिकित्सकानां सहायतायै सोत्साहं कार्यं कुर्वन्ति। श्रीनगरतः ईदृक् प्रयासस्य विषये अहं ज्ञातवान् अस्मि। अत्र डलसरोवरे बोट् एम्बुलेन्स् सर्विस् इति नौपरिचर्यासेवायाः आरम्भः कृतः। एषा सेवा श्रीनगरस्य तारिक अहमद पटलू महोदयेन आरब्धा अस्ति, यो हि वासनौकायाः स्वामी अस्ति। तस्य परिचर्यानौकायाः विषये जनजागरणाभियानं प्रचलति। असौ स्वीयपरिचर्यानौकातः उद्घोषणामपि करोति। अस्य प्रयासः अस्ति यज्जनाः मुखनासिकावरणकं स्थापयन्तु, अन्येषां च निवारणोपायानां पालनं कुर्वन्तु। जुलै मासस्य प्रथमदिवसे चिकित्सकदिवसेन साकं चार्टर्ड अकौण्टेण्ट्स् डे इति लेखाकारदिवसः अपि आयोज्यते। मया कतिपयवर्षाणि पूर्वं देशस्य लेखाकारेभ्यः देशे विश्वस्तरीयः भारतीयलेखाप्रतिष्ठानस्य उपहारः अध्यर्थितः आसीत्। अद्य अहं तेभ्यः अस्य पुनस्मारणं करोमि। अर्थव्यवस्थायां पारदर्शितायै पञ्जीकृतलेखाकर्मिणः श्रेष्ठां सकारात्मिकां च भूमिकां निर्वोढुं शक्नुवन्ति। अहं सर्वेभ्यः लेखाकारेभ्यः तेषां परिवारजनेभ्यश्च स्वीयशुभकामनाः व्याहरामि। मम प्रियाः देशवासिनः, कोरोनां विरुध्य भारतस्य सङ्घर्षस्य एका महती विशेषता अस्ति। अस्मिन् सङ्घर्षे प्रत्येकं जनेन स्वीयभूमिका निर्वोढा अस्ति। मया मन की बात माध्यमेन प्रायः अस्य उल्लेखः कृतोऽस्ति। तदापि नैकजनानाम् आक्षेपः भवति यत् तेषां विषये चर्चा न भवति। नैके जनाः, प्रत्युत बैंककर्मिणः भवन्तु, शिक्षकाः वा, लघुव्यापारिणः, आपणिकाः वा, आपणेषु कार्यरताः कर्मकराः, चलवैपणिकाः, भ्रातृभगिन्यश्च, सुरक्षाकर्मिणः, पत्रवाहकाः, पत्रालयकार्मिकाः वा, एषा सूचिः वस्तुतः सुदीर्घा वर्तते। शासनप्रशासने असङ्ख्यजनाः स्वीयेषु भिन्नस्तरेषु संलग्नाः अवर्तन्त। सखायः, भवद्भिः सम्भवतः भारतसर्वकारस्य सचिवस्य गुरुप्रसादमहापात्रमहोदयस्य नाम श्रुतं भवेत्। अहम् अद्य मन की बात
कार्यक्रमे तस्य चर्चां कर्तुमिच्छामि। गुरुप्रसादः कोरोनापीडितः जातः। असौ चिकित्सालये प्रविष्टः आसीत्। स्वीयकार्यं चापि निभालयति स्म। देशे प्राणवायूत्पादनम् अभिवर्धतु, सुदूरक्षेत्रेषु अस्यापूर्तिः भवतु इति कृत्वा अनेन अहर्निशं कार्यमाचरितम्। एकतः न्यायालयानां निर्देशः, अपरतः वार्तामाध्यमानाम् आपीडनं। परमनेन नैकदिशासु साकल्येन सङ्घर्षः प्रवर्तितः। रुग्णावस्थायामपि अनेन स्वीयदायित्वात् नैव विरमितम्। अवरोधितः सत्यप्यसौ प्राणवायु आपूर्तिविषयकवार्तासु साग्रहम् उपस्थितः भवति स्म। असौ देशवासिनां कृते चिन्तितः अवर्तत, येन चिकित्सालये स्वीयस्वास्थ्यस्य चिन्ताम् अपाकृत्य देशवासिभिः प्राणवायु आपूर्ति सुनिश्चेतुं सत्प्रयासः कृतः। अस्माकं सर्वेषां कृते दुःखदवृत्तमस्ति यत् देशेन एषः कर्मयोगी निर्मुषितोऽस्ति। कोरोनारोगेण असौ अस्माद् वियुक्तः कृतः। एतादृशाः असङ्ख्यजनाः सन्ति येषां चर्चा कदापि नावर्तत। ईदृशेभ्यः प्रत्येकं प्रति अस्माकम् एषः एव श्रद्धाञ्जलिः यद्वयं कोविड् निवारणोपायानां परिपालनं कुर्याम। सूच्यौषधिसेवनम् अवश्यम् आचरेम। मम प्रियाः देशवासिनः, मन की बात इत्यस्य सर्वोत्तमगुणः अस्ति यदेतस्मिन् ममापेक्षया भवतां योगदानम् अधिकतरं भवति। साम्प्रतमेव मया नमो ऐप् इत्युपरि सन्देशावलोकितः यद्धि चेन्नैतः थिरु आर् गुरुप्रसादस्य अस्ति। तेन यल्लिखितं तद् भवद्भिः अपि रोचिष्यते। तेन लिखितमस्ति यदसौ मन की बात इत्यस्य नियमितः श्रोता अस्ति। अहं गुरुप्रसादस्य सन्देशतः कतिपयपङ्क्तयः उद्धरामि। असौ लिखति यत् यदापि भवान् तमिलनाडुविषये कथयति मम रुचिः अधिकतरा जायते। भवान् तमिलभाषायाः, तमिलसंस्कृतेः महत्तायाः, तमिलपर्वणां, तमिलनाडोः प्रमुखस्थानानाम् अपि चर्चां कृतवान् अस्ति। गुरुप्रसादः अग्रे लिखति यत् मन की बात कार्यक्रमे मया तमिलनाडुवासिनाम् उपलब्धिविषये नैकवारं चर्चितमस्ति। थुरुकुरलं प्रति भवतां स्नेहः, थिरुवल्लुवरमहोदयं प्रति भवतः आदरश्च अपरिमितः अस्ति इति कृत्वा मया मन की बात माध्यमेन तमिलनाडुविषये यत् किमपि कथितमस्ति तेषां सङ्कलनेन एका ई-पुस्तिका परिकल्पिता अस्ति। अपि भवन्तः एतस्याः ई-पुस्तिकायाः विषये किमपि कथयिष्यन्ति, अपि च एतस्याः नमो ऐप् माध्यमेन विमोचनं करिष्यन्ति? धन्यवादः। एतदहं गुरुप्रसादस्य पत्रं भवतः समक्षम् अपठम्। गुरुप्रसादवर्य, भवतः सन्देशं पठित्वा अत्यानन्दम् अन्वभवम्। साम्प्रतं स्वीय ई-पुस्तिकायाम् अन्यमेकं पृष्ठं योजयतु। नान तमिलकला चाराक्तिनपेरिये अभिमानी, नान उलगतलये पलमायां तमिलमोलियनपेरिये अभिमानी। उच्चारणस्य दोषः अवश्यं भविष्यति, परं मम प्रयासः स्नेहश्च कदापि न्यूनतरः न भविष्यति। ये तमिलभाषिणः न सन्ति तेभ्यः अहं सूचयितुम् इच्छामि यत् गुरुप्रसादाय मया कथितमस्ति अहं तमिलसंस्कृतेः महत्प्रशंसकः अस्मि। अहं संसारस्य प्राचीनतमायाः तमिलभाषायाः बृहत् प्रशंसकः अस्मि। सखायः, विश्वस्य प्राचीनतमा भाषा अस्माकं देशस्य अस्ति। प्रत्येकं भारतवासिना एतस्याः गुणगानं करणीयम् एव। तस्याः उपरि गर्वः अपि अनुभवितव्यः। अहमपि तमिलभाषाविषये अतीव गर्वमनुभवामि। गुरुप्रसादवर्य, भवतः एषः प्रयासः मह्यं नूतनदृष्टिप्रदायकः। यदाहं मन की बात करोमि तदा सहजतया सरलतया चात्मानं प्रकाशयामि। मया ज्ञातं नासीत् यदस्य एषः अपि तत्त्वः अवर्तत। भवता यदा अतीतानां सर्वासां चर्चाणां सङ्ग्रहः कृतः
तदा मयापि न एकदा अपि तु वारद्वयम् अयं पठितः। गुरुप्रसाद महोदय, अहम् एतत् पुस्तिकां नमो ऐप् उपरि अवश्यमेव आरोपितां कारयिष्यामि। भाविप्रयासानां कृते भवद्भ्यः बहु शुभकामनाः। मम प्रियाः देशवासिनः, अस्माभिः अद्य कोरोना काठिन्यानाम् अवधानानां विषयेषु देशस्य देशवासिनां चोपलब्धीनां विषये सविस्तरं चर्चितमस्ति। साम्प्रतम् अन्यः एकः महनीयावसरः अस्माकं पुरतः प्रवर्तते। अगस्त मासस्य 15 दिनम् आगम्यमानमस्ति। स्वतन्त्रतायाः 75 वर्षाणाम् अमृतमहोत्सवः अस्माकं कृते महत् प्रेरणास्पदः वर्तते। वयं देशाय जीवनधारणं कुर्याम। स्वतन्त्रतायाः सङ्घर्षः देशं प्रति हुतात्मनां कथा अस्ति। स्वतन्त्रताप्राप्त्यनन्तरम् अस्माभिः देशाय जीवनधारणस्य समयत्वेन स्थापयितव्यः। इण्डिया फस्ट् इत्यस्माकं मन्त्रत्वेन भवितव्यम्। अस्माकं प्रत्येकं निर्णयः विचारश्च इण्डिया फस्ट् इत्यनुसारेण करणीयः। सखायः, अमृतमहोत्सवे देशेन नैकानि सामूहिकलक्ष्यानि अपि निर्धारितानि। यथास्माभिः स्वीयस्वाधीनतायोद्धॄणां स्मरणपुरस्सरं तैः सम्बद्धमितिहासं पुनर्जीवितं करणीयमस्ति। भवद्भिः स्मरणीयं भवेत् यत् मन की बात माध्यमेन मया युवजनाः स्वाधीनतासङ्ग्रामविषये लेखनाय, शोधाय, इतिहासपुनर्जीवनीकरणाय आहूताः। अस्य लक्ष्यमासीत् यत् प्रतिभासम्पन्नाः युवजनाः स्वीयविचारैः, लेखैः, लेखनशैल्या च अग्रे सरन्तु। मया एतद् दृष्ट्वा सुखानुभूतः यत् अत्यल्पसमये एव 250 युवानः कार्यमिदं सम्पादनार्थम् अग्रेसराः सन्ति। सखायः, एषः रुचिकरः यत् 19विंशत्याः वा शताब्दयोः युद्धानां चर्चा तु प्रायः भवत्येव। परं सौख्यं तु तदा भवति यदा 21शताब्दौ उत्पन्नैः युवमित्रैः 19विंशत्याः वा शताब्द्याः स्वातन्त्र्यसङ्घर्षः जनानां पुरतः प्रकाशनस्य दायित्वं निर्व्यूढमस्ति। एतज्जनैः स्वीयकार्यस्य सम्पूर्णविवरणं माइगोव इत्यत्र प्रेषितमस्ति। एते जनाः आङ्ग्ल, तमिल, कन्नड, बाङ्ग्ला, तेलुगु, मराठी, मलयालम, गुजराती इत्यादिषु देशस्य विविधभाषासु स्वातन्त्र्यसङ्ग्रामविषये लेखिष्यन्ति। कोऽपि स्वाधीनतासङ्ग्रामसम्बद्धस्य स्वपरिवेशस्य ज्ञानमाकलयति, अन्यश्च आदिवासिस्वाधीनतासेनानिनां विषये पुस्तकं लिखति। एषः उत्तमारम्भः वर्तते। मम भवतां प्रति अनुरोधः अस्ति यद् अमृतमहोत्सवेन यथापि आत्मानं सम्बद्धान् कर्तुं शक्नुवन्ति तथा अवश्यमेव कुर्वन्तु। एतदस्माकं सौभाग्यं यद्वयं स्वतन्त्रतायाः 75वर्षपूर्तिपर्वणः साक्षिणः स्मः इति कृत्वा आगामिवारं यदा मन की बात माध्यमेन मिलिष्यामः तदा अमृतमहोत्सवस्य अन्यासामपि सन्नद्धतानां विषये चर्चयिष्यामः। भवन्तः स्वस्थाः भवन्तु, कोरोना प्रतीकारनियमानां पालनं कुर्वन्तः अग्रे सरन्तु, स्वीयनूतनप्रयासैः देशम् एवमेव सगतिं कुर्वन्तु। एताभिरेव शुभकामनाभिः साकं बहुशः धन्यवादाः।